अथ दुर्गा सूक्तम्। ॐ जातवेदसे सुनवामसोमा मराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलानूर्वे भवातोकाय तनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरिताति पर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाजितं सहमानमुग्रमग्निं हुवेम परमात्सदस्थात् स न पर्षदते दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोचिकमिड्यो अध्वरेषु सनाच्य होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीं लोक इयमादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् इति दुर्गा सूक्तम्। ॐ शान्तिः शान्तिः शान्तिः।